ಶ್ರೀಲಕ್ಷ್ಮೀ ಹೃದಯಸ್ತೋತ್ರ. ಶ್ರೀಲಕ್ಷ್ಮೀ ಹೃದಯಸ್ತೋತ್ರ ಓದಿದ ಪ್ರತಿ ಬಾರಿ ಶ್ರೀ ನಾರಾಯಣ ಹೃದಯ ಸ್ತೋತ್ರನೂ ಓದಬೇಕು. ಶ್ರೀಲಕ್ಷ್ಮೀ ಹೃದಯ ಸ್ತೋತ್ರಂ. ಅಸ್ಯ ಶ್ರೀ ಮಹಾಲಕ್ಷ್ಮೀ ಹೃದಯ ಸ್ತೋತ್ರ ಮಹಾಮಂತ್ರಸ್ಯ ಭಾರ್ಗವ ಋಷಿಃ, ಅನುಷ್ಠುಪಾದಿನಿ, ನಾನಾ ಛಂದಾಂಸಿ, ಆದ್ಯಾದಿ ಶ್ರೀ ಮಹಾಲಕ್ಷ್ಮೀರ್ದೇವತಾ, ಶ್ರೀಂ ಬೀಜಂ, ಹ್ರೀಂ ಶಕ್ತಿಃ, ಐಂ ಕೀಲಕಂ, ಆದ್ಯಾದಿ ಮಹಾಲಕ್ಷ್ಮೀ ಪ್ರಸಾದ ಸಿದ್ಧ್ಯರ್ಥಂ ಜಪೇ ವಿನಿಯೋಗಃ. ಋಷ್ಯಾದಿನ್ಯಾಸಃ. ಓಂ ಭಾರ್ಗವ ಋಷಯೇ ನಮಃ ಶಿರಸಿ. ಓಂ ಅನುಷ್ಠುಪಾದಿ ನಾನಾ ಛಂದೋಭ್ಯೋ ನಮೋ ಮುಖೇ. ಓಂ ಆದ್ಯಾದಿ ಶ್ರೀ ಮಹಾಲಕ್ಷ್ಮೀ ದೇವತಾಯೈ ನಮೋ ಹೃದಯೇ. ಓಂ ಶ್ರೀಂ ಬೀಜಾಯ ನಮೋ ಗುಹ್ಯೇ. ಓಂ ಹ್ರೀಂ ಶಕ್ತಯೇ ನಮಃ ಪಾದಯೋಃ. ಓಂ ಐಂ ಕೀಲಕಾಯ ನಮೋ ನಾಭೌ. ಓಂ ವಿನಿಯೋಗಾಯ ನಮಃ ಸರ್ವಾಂಗೇ. ಕರನ್ಯಾಸಃ. ಓಂ ಶ್ರೀಂ ಅಂಗುಷ್ಟಾಭ್ಯಾಂ ನಮಃ. ಓಂ ಹ್ರೀಂ ತರ್ಜನೀಭ್ಯಾಂ ನಮಃ. ಓಂ ಐಂ ಮಧ್ಯಮಾಭ್ಯಾಂ ನಮಃ. ಓಂ ಶ್ರೀಂ ಅನಾಮಿಕಾಭ್ಯಾಂ ನಮಃ. ಓಂ ಹ್ರೀಂ ಕನಿಷ್ಠಿಕಾಭ್ಯಾಂ ನಮಃ. ಓಂ ಐಂ ಕರತಲಕರಪೃಷ್ಠಾಭ್ಯಾಂ ನಮಃ. ಅಂಗನ್ಯಾಸಃ. ಓಂ ಶ್ರೀಂ ಹೃದಯಾಯ ನಮಃ. ಓಂ ಹ್ರೀಂ ಶಿರಸೇ ಸ್ವಾಹಾ. ಓಂ ಐಂ ಶಿಖಾಯ ವೌಷಟ್. ಓಂ ಶ್ರೀಂ ಕವಚಾಯ ಹುಂ. ಓಂ ಹ್ರೀಂ ನೇತ್ರತ್ರಯಾಯ ವೌಷಟ್. ಓಂ ಐಂ ಅಸ್ತ್ರಾಯ ಫಟ್. ಓಂ ಶ್ರೀಂ ಹ್ರೀಂ ಐಂ ಇತಿ ದಿಗ್ಬಂಧಃ. ಅಥ ಧ್ಯಾನಂ. ಹಸ್ತದ್ವಯೇನ ಕಮಲೇ ಧಾರಯಂತೀಂ ಸ್ವಲೀಲಯಾ ಹಾರನೂಪೂರ ಸಂಯುಕ್ತಾಂ ಲಕ್ಷ್ಮೀಂ ದೇವೀಂ ವಿಚಿಂತಯೇ. ಕೌಶೇಯಪೀತವಸನಾಮರವಿಂದನೇತ್ರಾಂ ಪದ್ಮದ್ವಯಾಭಯವರೋದ್ಯತ ಪದ್ಮಹಸ್ತಾಂ ಉದ್ಯಚ್ಛತಾರ್ಕಸದೃಶೀಂ ಪರಮಾಂಕಸಂಸ್ಥಾಂ ಧ್ಯಾಯೋದ್ವಿದೀಶನಪ್ತಪಾದಯುಗಾಂ ಜನಿತ್ರೀಂ ಪೀತವಸ್ತ್ರಾಂ ಸುವರ್ಣಾಂಗೀಂ ಪದ್ಮಹಸ್ತಾದ್ವಯಾನ್ವಿತಾಂ ಲಕ್ಷ್ಮೀಂ ಧ್ಯಾತ್ವೇತಿ ಮಂತ್ರೇಣ ಸ ಭವೇತ್ ಪೃಥಿವೀಪತಿಃ. ಮಾತುಲುಂಗಂ ಗದಾಂ ಖೇಟಂ ಪಾಣೌ ಪಾತ್ರಂ ಚ ಬಿಭ್ರತಿ ನಾಗಂ ಲಿಂಗಂ ಚ ಯೋನಿಂ ಚ ಬಿಭ್ರತಿಂ ಚೈವ ಮೂರ್ಧನಿ. ಸ್ತೋತ್ರಂ. ವಂದೇ ಲಕ್ಷ್ಮೀಂ ಪರಶಿವಮಯೀಂ ಶುದ್ಧಜಂಬೂನದಾಭಾಂ ತೇಜೋರೂಪಂ ಕನಕವಸನಾಂ ಸರ್ವಭೂಷೋಜ್ವಲಾಂಗೀಂ ಬೀಜಾಪೂರಂ ಕನಕಕಲಶಂ ಹೇಮಪದ್ಮಂ ದದಾನಾಮಾದ್ಯಾಂ ಶಕ್ತಿಂ ಸಕಲಜನನೀಂ ವಿಷ್ಣುವಾಮಾಂಕಸಂಸ್ಥಾಂ ಶ್ರೀಮತ್ಸೌಭಾಗ್ಯಜನನೀಂ ಸ್ತೌಮಿ ಲಕ್ಷ್ಮೀಂ ಸನಾತನೀಂ ಸರ್ವಕಾಮಫಲಾವಾಪ್ತಿ ಸಾಧನೈಕಸುಖಾವಹಂ. ಸ್ಮರಾಮಿ ನಿತ್ಯಂ ದೇವೇಶಿ ತ್ವಯಾ ಪ್ರೇರಿತಮಾನಸಃ ತ್ವದಾಜ್ಞಾಂ ಶಿರಸಾ ಧೃತ್ವಾ ಭಜಾಮಿ ಪರಮೇಶ್ವರೀಂ. ಸಮಸ್ತಸಂಪತ್ಸುಖದಾಂ ಮಹಾಶ್ರಿಯಂ ಸಮಸ್ತಸೌಭಾಗ್ಯಕರೀಂ ಮಹಾಶ್ರಿಯಂ ಸಮಸ್ತಕಲ್ಯಾಣಕರೀಂ ಮಹಾಶ್ರಿಯಂ ಭಜಾಮ್ಯಹಂ ಜ್ಞಾನಕರೀಂ ಮಹಾಶ್ರಿಯಂ. विज्ञानसम्पत्सुखदां सनातिनीं। विचित्रवाग्भूतिकरीं मनोहराम् अनन्तसम्मोदसुखप्रदायिनीं नमाम्यहं भूतिकरीं हरिप्रियां। समस्तभूतान्तरसंस्थिता त्वं समस्तभोक्त्रीश्वरी विश्वरूपे। तन्नास्ति यत्त्वद्व्यतिरिक्तवस्तु त्वत्पादपद्मं प्रणमाम्यहं श्री। दारिद्र्यदुःखौघतमोहहन्त्री त्वत्पादपद्मं मयि सन्निधत्स्व। दीनार्तिविच्छेदनहेतुभूते कृपाकटाक्षैरभिषिञ्च मां श्री। अम्ब प्रसीद करुणासुधयार्द्रदृष्ट्या मां त्वत्कृपाद्रविणगेहमिमं कुरुष्व। आलोकया प्रणतः हृद्गतशोकहन्त्री त्वत्पादपद्मयुगलं प्रणमाम्यहं श्री। शान्त्यै नमोऽस्तु शरणागतरक्षणायै कान्त्यै नमोऽस्तु कमनीयगुणाश्रयायै। क्षान्त्यै नमोऽस्तु दुरितक्षयकारणायै धात्र्यै नमोऽस्तु धनधान्यसमृद्धिदायै। शक्त्यै नमोऽस्तु शशिशेखरसंस्तुतायै रत्यै नमोऽस्तु रजनीकरसोदरायै। भक्त्यै नमोऽस्तु भवसागरतारकायै मत्यै नमोऽस्तु मधुसूदनवल्लभायै। लक्ष्म्यै नमोऽस्तु शुभलक्षणलक्षितायै सिद्ध्यै नमोऽस्तु शिवसिद्धसुपूजितायै। धृत्यै नमोऽस्त्वमितदुर्गतिभञ्जनायै गत्यै नमोऽस्तु वरसद्गतिदायिकायै। देव्यै नमोऽस्तु दिवि देवगणार्चितायै भूत्यै नमोऽस्तु भुवनार्तिविनाशनायै। धात्र्यै नमोऽस्तु धरणीधरवल्लभायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै। सुत्रीव दारिद्र्यविदुःखहन्त्रै नमोऽस्तु ते सर्वभयापहन्त्रै। श्रीविष्णुवक्षस्थलसंस्थितायै नमो नमः सर्वविभूतिदायै। जयतु जयतु लक्ष्मीर्लक्षणालङ्कृताङ्गी जयतु जयतु पद्मा पद्मसद्माभिवन्द्य। जयतु जयतु विद्या विष्णुवामाङ्कसंस्था जयतु जयतु सम्यक् सर्वसम्पत्करी श्री। जयतु जयतु देवी देवसङ्गाभिपूज्या जयतु जयतु भद्रा भार्गवी भाग्यरूपा। जयतु जयतु नित्या निर्मलज्ञानवेद्या जयतु जयतु सत्या सर्वभूतान्तरस्था। जयतु जयतु रम्या रत्नगर्भान्तरस्था जयतु जयतु शुद्धा शुद्धजम्बूनधाभा। जयतु जयतु कान्ता कान्तिमद्भासिताङ्गी जयतु जयतु शान्ता शीघ्रमागच्छ सौम्ये। यस्यः कलायः कमलोद्भवाद्य रुद्राश्च शक्रप्रमुखाश्च देवः जीवन्ति सर्वेऽपि सशक्तयस्ते प्रभुत्वमाप्ता परमायुषस्ते। लिलेखनिटिले विधिर्मम लिपिं विसृज्यान्तरं त्वया विलिखितव्यमेतदिति तत्फलप्राप्तये तदन्तरफले स्फुटं कमलवासिनी श्रीरिमां समर्पय समृद्धिकां सकलभाग्यसंसूचिकाम्। कलया ते यथा देवी जीवन्ति सचराचराः तथा सम्पत्करे लक्ष्मी सर्वदा सम्प्रसीद मे। यथा विष्णुर्ध्रुवे नित्यं स्वकलां संन्यवेशयत् तथैव स्वकलां लक्ष्मीमयी सम्यक् समर्पय। सर्वसौख्यप्रदे देवी भक्तानामभयप्रदे अचलां कुरु यत्नेन कलां मयि निवेशिताम्। मुदास्तां मत्फाले परमपदलक्ष्मीः स्फुटकला सदा वैकुण्ठश्रीर्निवसतु कला मे नयनयोः। वसेत् सत्ये लोके मम वचसि लक्ष्मीर्वरकला। श्रियः श्वेतद्वीपे निवसतु कला मे स्वकरयो। तावन्नित्यं ममाङ्गेषु क्षीराब्धौ श्रीकला वसेत्। सूर्याचन्द्रमसौ यावद्यावलक्ष्मीपतिः श्रिया। सर्वमङ्गलसम्पूर्णा सर्वैश्वर्यसमन्विता। आद्यादिश्रीमहालक्ष्मी त्वत्कला मयि तिष्ठतु। अज्ञानतिमिरं हन्तुं शुद्धज्ञानप्रकाशिका। सर्वैश्वर्यप्रदा मेस्तु त्वत्कला मयि संस्थिता। अलक्ष्मीं हरतु क्षिप्रं तमः सूर्यप्रभा यथा। वितनोतु मम श्रेयस्त्वत्कला मयि संस्थिता। ऐश्वर्यमङ्गलोत्पत्तिस्त्वत्कलायां निधीयते। मयि तस्मात् कृतार्थोऽस्मि पात्रमस्मि स्थितेस्तव। भवदावेशभाग्यार्हो भाग्यवानस्मि भार्गवी। त्वत्प्रसादात् पवित्रोऽहं लोकमातर्नमोऽस्तु ते। पुनासि मां त्वत्कलायैव यस्मादतः समागच्छ ममाग्रतस्त्वं। परं पदं श्रीर्भव सुप्रसन्ना। मय्यच्युतेन प्रविशादिलक्ष्मीः। श्रीवैकुण्ठस्थिते लक्ष्मी समागच्छ ममाग्रतः। नारायणेन सह मां कृपादृष्ट्यावलोकय। सत्यलोकस्थिते लक्ष्मी त्वं ममागच्छ सन्निधिम्। वासुदेवेन सहिता प्रसीद वरदा भव। श्वेतद्वीपस्थिते लक्ष्मी शीघ्रमागच्छ सुव्रते। विष्णुना सहिते देवी जगन्मातः प्रसीद मे। क्षीराम्बुधिस्थिते लक्ष्मी समागच्छ समाधव। त्वत्कृपादृष्टिसुधया सततं मां विलोकय। रत्नगर्भस्थिते लक्ष्मी परिपूर्णे हिरण्मये। समागच्छ समागच्छ स्थित्वाशु पुरुतो मम। स्थिरा भव महालक्ष्मी निश्चला भव निर्मले। प्रसन्ने कमले देवी प्रसन्न हृदया भव। श्रीधरे श्रीमहाभूते त्वदन्तस्तं महानिधिं। शीघ्रमुद्धृत्य पुरतः प्रदर्शय समर्पय। वसुन्धरे श्रीवसुधे वसुदोग्धृकृपामये। त्वत्तुक्षिगतः सर्वस्वं शीघ्रं मे सम्प्रदर्शय। विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे। त्वद्गर्भगतहेमादीन् सम्प्रदर्शय दर्शय। रसातलगते लक्ष्मी शीघ्रमागच्छ मे पुरः। न जाने परमं रूपं मातर्मे सम्प्रदर्शय। आविर्भव मनोवेगाच्छीघ्रमागच्छ मे पुरः। मा वत्सभैरिहेत्युक्त्वा कामं गौरिव रक्ष माम्। देवी शीघ्रं समागच्छ धरणीगर्भसंस्थिते। मातस्त्वद्भृत्योऽहं मृगयो त्वां कुतूहलात्। उत्तिष्ठ जागृहि त्वं मे समुत्तिष्ठ सुजागृहि। अक्षयान् हेमकलशान् सुवर्णेन सुपूरितान्। निक्षेपान् मे समाकृष्य समुद्धृत्य ममाग्रतः। समुन्नतानना भूत्वा समादेहि धरान्तरात्। मत्सन्निधिं समागच्छ मदाहितकृपारसात्। प्रसीद श्रेयसां दोग्ध्री लक्ष्मीर्मे नयनाग्रतः। अत्रोपविश लक्ष्मि त्वं स्थिरा भव हिरण्मये। सुस्थिरा भव सम्प्रीत्या प्रसीद वरदा भव। आनीतांस्तु तथा देवी निधीन्मे सम्प्रदर्शय। अव्यक्षणेन सहसा दत्त्वा संरक्ष मां सदा। मयि तिष्ठा तथा नित्यं यथेन्द्रादिषु तिष्ठसि। अभयं कुरु मे देवी महालक्ष्मीर्नमोऽस्तु ते। समागच्छ महालक्ष्मी शुद्धजम्बूनदप्रभे प्रभे। प्रसीद पुरतः स्थित्वा प्रणतं मां विलोकय। लक्ष्मीर्भुवं गता भासि यत्र यत्र हिरण्मयी। तत्र तत्र स्थिता त्वं मे तव रूपं प्रदर्शय। क्रीडन्ती बहुधा भूमौ परिपूर्णकृपामयी। मम मूर्धनि ते हस्तमविलम्बितमर्पय। फलद्भाग्योदये लक्ष्मी समस्तपुरवासिनी। प्रसीद मे महालक्ष्मी परिपूर्णमनोरथे। अयोध्यादिषु सर्वेषु नगरेषु समास्थिते। वैभवैर्विद्यैर्युक्तैः समागच्छ मुदान्विते। समागच्छ समागच्छ ममाग्रे भव सुस्थिरा। करुणारसनिष्यन्दनेत्रद्वयविलासिनी। सन्निधत्स्व महालक्ष्मी त्वत्पाणिं मम मस्तके। करुणासुधया मां त्वमभिषिञ्च्य स्थिरं कुरु। सर्वराजगृहे लक्ष्मी समागच्छ बलान्विते। स्थित्वाशु पुरुतो मेऽद्य प्रसादेनाभयं कुरु। सादरं मस्तके हस्तं मम त्वं कृपयार्पय। सर्वराजगृहे लक्ष्मीर्त्वत्कला मयि तिष्ठतु। आद्यादिश्रीमहालक्ष्मी विष्णुवामाङ्क संस्थिते। प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतम्। प्रसीद मे महालक्ष्मी सुप्रसीद महाशिवे। अचला भव सम्प्रीत्या सुस्थिरा भव मद्गृहे। यावत्तिष्ठन्ति वेदाश्च यावश्चन्द्रदिवाकरौ। यावद्विष्णुश्च यावत्त्वं तावत् कुरु कृपां मयि। चान्द्रीकला यथा शुक्ले वर्धते सा दिने दिने। तथा दया ते मय्येव वर्धतामभिवर्धताम्। यथा वैकुण्ठनगरे यथा वै क्षीरसागरे। तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह। योगिनां हृदये नित्यं यथा तिष्ठसि विष्णुना। तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह। नारायणस्य हृदये भवति यथास्ते। नारायणोऽपि तव हृत्कमले यथास्ते। नारायणस्त्वमपि नित्यमुभौ तथैव। तौ तिष्ठतां हृदि ममापि दयान्वितौ श्री। विज्ञानवृद्धिं हृदये कुरु श्री। सौभाग्यवृद्धिं कुरु मे गृहे श्री। दयासुवृद्धिं कुरुतां मयि श्रीं। सुवर्णवृद्धिं कुरु मे गृहे श्री। न मां त्यजेतः श्रितकल्पवल्ली। सद्भक्तचिन्तामणिकामधेनो। विश्वस्य मातर्भव सुप्रसन्ना। गृहे कलत्रेषु च पुत्रवर्गे। आद्यादिमाये त्वमजाण्डबीजं। त्वमेव साकारनिराकृतिस्त्वं। त्वया धृताश्चाब्जभवाण्ड सङ्घाश्चित्रं चरित्रं तव देवि विष्णो। ब्रह्मरुद्रादये देवा वेदाश्चापि न शक्नुयुः। महिमानं तव स्तोतुं मन्दोऽहं शक्नुयां कथम्। अम्ब त्वद्दत्सवाक्यानि सूक्तासूक्तानि यानि च। तानि स्वीकुरु सर्वज्ञे दयालुत्वेन सादरम्। भवतीं शरणं गत्वा कृतार्था स्युः पुरातना। इति सञ्चित्य मनसा त्वामहं शरणं व्रजे। अनन्ता नित्यसुखिनस्त्वद्भक्त्यास्त्वत्परायणः। इति वेदप्रमाणाद्धि देवी त्वां शरणं व्रजे। तव प्रतिज्ञामद्भक्ता न नश्यन्त्यपि क्वचित्। इति सञ्चित्य सञ्चित्य प्राणान् सन्धारयाम्यहम्। त्वदधीनस्त्वहं मातस्त्वत्कृपया मयि विद्यते। यावत् सम्पूर्णकामः स्यात्तावद्देहि दयानिधे। क्षणमात्रं न शक्नोमि जीवितुं त्वत्कृपां विना। न जीवन्तीह जलजा जलं त्यक्त्वा जलग्रह। यथा हि पुत्रवात्सल्याज्जननी प्रस्नुतस्तनी वत्सं त्वरितमागत्य सम्प्रीणयति वत्सला। यदि स्यां तव पुत्रोऽहं माता त्वं यदि मामकी। दयापयोधरस्तन्या सुधाभिरभिषिञ्च माम्। मृग्योणगुणलेशोऽपि मयि दोषैकमन्दिरे। पांसूनां वृष्टिबिन्दूनां दोषाणां च न मे मतिः। पापिनामहमेव्याग्रो दयालूनां त्वमग्रणिः। दयानीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये। विधिनाहं न सृष्टश्चेन्न स्यात्तव दयालुता। आमयो वा न सृष्टश्चेदौषधस्य वृथोदयः। कृपामदग्रजां किं ते अहं किं वा तदग्रजः। विचार्य देहि मे वित्तं तव देवी दयानिधे। माता पिता त्वं गुरुसद्गतिः श्रीस्त्वमेव सञ्जीवनहेतुभूता। अन्यं न मन्ये जगदेकनाथे त्वमेव सर्वं मम देवि सत्ये। आद्यादिलक्ष्मीर्भव सुप्रसन्ना विशुद्धविज्ञान सुखैकदोघ्रिद्री। अज्ञानहन्त्री त्रिगुणातिरिक्ता प्रज्ञाननेत्री भव सुप्रसन्ना। अशेषवाग्जाड्यमलापहन्त्री नवं नवं स्पष्टसुवाक्प्रदायिनी। ममेह जिह्वाग्रसुरङ्गनर्तकी भवप्रसन्ना वदने च मे श्रीः। समस्तसम्पत्सु विराजमाना समस्ततेजश्चयभासमाना। विष्णुप्रिये त्वं भवदीप्यमाना वाग्देवता मे नयने प्रसन्ना। सर्वप्रदर्शे सकलार्थदे त्वं प्रभासुलावण्यदयाप्रदोग्ध्री। सुवर्णदे त्वं सुमुखी भव श्रीर्हिरण्मयी मे नयने प्रसन्ना। सर्वार्थदा सर्वजगत्प्रसूतिः सर्वेश्वरी सर्वभयापहन्त्री। सर्वोन्नता त्वं सुमुखी भव श्रीर्हिरण्मयी मे नयने प्रसन्ना। समस्तविघ्नौघविनाशकारिणी समस्तभक्तोद्धरणे विचक्षणा। अनन्तसौभाग्यसुखप्रदायिनी हिरण्मयी मे नयने प्रसन्ना। देवि प्रसीद दयनीयतमाय मह्यं देवादिनाथ भवदेव गणाभिवन्द्ये। मातस्तथैव भव सन्निहितादृशोर्मे पत्या समं मम मुखे भव सुप्रसन्ना। मा वत्सभैरभयदानकरोऽर्पितस्ते मौलौ ममेति मयि दीनदयानुकम्पे। मातः समर्पयामुदा करुणाकटाक्षं माङ्गल्यबीजमिह नः सृज जन्म मातः। कटाक्ष इह कामधुक्तव मनस्तु चिन्तामणिः करः सुरतरुः सदा नवनिधिस्त्वमेवेन्दिरे। भवे तव दयारसो मम रसायनं चान्वहं मुखं तव कलानिधिर्विधवाञ्छितार्थप्रदम्। यथा रसस्पर्शनतो यसोऽपि सुवर्णता स्यात्कमले तथा ते कटाक्षसंसर्शनतो जनानां मम मङ्गलानामपि। मङ्गलत्वं देहीति नास्तीति वचः प्रवेशाद्भितो रमे त्वां शरणं प्रपद्ये। अतः सदास्मिन्नभयप्रदां त्वं सहैव पत्या मयि सन्निधेहि। कल्पद्रुवेण मणिना सहिता सुरम्या श्रीस्ते कलामयी रसेन रसायनेन आस्तां यतो मम शिरः करदृष्टिपाद सृष्टाः सुवर्णवपुषः स्थिरजङ्गमः स्यु। आद्यादिविष्णो स्थिरधर्मपत्नी त्वमेव पत्या मयि सन्निधेहि। आद्यादिलक्ष्मी त्वदनुग्रहेण पदे पदे मे निधिदर्शनं स्यात्। आद्यादिलक्ष्मी हृदयं पठेद्यः स राज्यलक्ष्मीमचलां तनोति। महादरिद्रोऽपि भवेद्धनाढ्यस्तदन्वये श्रीस्थिरतां प्रयाति। यस्य स्मरणमात्रेण तुष्टा स्याद्विष्णुवल्लभा तस्याभीष्टं तदत्याशु तं पालयति पुत्रवत्। इदं रहस्यं हृदयं सर्वकामफलप्रदं जपः 5000 तु पुरश्चरणमुच्यते। त्रिकालमेककालं वा नरो भक्तिसमन्वितः यः पठेच्छृणुयाद्वापि स याति परमां श्रियं। महालक्ष्मीं समुद्दिश्य निशि भार्गववासरे इदं श्रीहृदयं जप्त्वा 5 वारं धनी भवेत्। अनेन हृदयेनान्नं गर्भिण्या अभिमन्त्रितं ददाति तत्कुले पुत्रो जायते श्रीपतिः स्वयं। नरेण वाथवा नार्या लक्ष्मी हृदयमन्त्रिते जलेऽपि ते च तद्वंशे मन्दभाग्यो न जायते। य आश्विने मासि च शुक्लपक्षे रमोत्सवे सन्निहिते सुभक्त्या पठेत्थैकोत्तरवारवृद्ध्या लभेत्स्य सौवर्णमयीं सुवृष्टिं। य एकभक्तोऽन्वहमेकवर्षं विशुद्धतिः 70 वारजापि समन्दभाग्योऽपि रमाकटाक्षाद्भवेत् सहस्राक्ष शताधिकश्री। श्रीशाङ्घ्रीभक्तिं हरिदासदास्यं प्रसन्नमन्त्रार्थदृढैकनिष्ठां गुरोः स्मृतिं निर्मलबोधबुद्धिं प्रदेहि मातहं परमं पदं श्री। पृथ्वीपतित्वं पुरुषोत्तमत्वं विभूतिवासं विविधार्थसिद्धिं सम्पूर्णकीर्तिं बहुवर्षभोगं प्रदेहि मे लक्ष्मि पुनः पुनस्त्वं। वादार्थसिद्धिं बहुलोकवश्यं वयःस्थिरत्वं ललनासुभोगं पौत्रादिलब्धिं सकलार्थसिद्धिं प्रदेहि मे भार्गवी जन्म जन्मनि। सुवर्णवृद्धिं कुरु मे गृहे श्री सुधान्यवृद्धिं कुरु मे गृहे श्री कल्याणवृद्धिं कुरु मे गृहे श्री विभूतिवृद्धिं कुरु मे गृहे श्री। ध्यायेर्लक्ष्मीं प्रहसितमुखीं कोटिबालार्कभासां विद्युद्वर्णां वरवरधरां भूषणाढ्यां सुशोभां बीजापूरं सरसिजयुगं बिभ्रतीं स्वर्णपात्रं भर्तायुक्तं मुहुरभयदां मह्यमप्यच्युतश्री। गुह्यातिगुह्यगोप्तृत्वं गृहाणास्मत्कृतं जपं सिद्धिर्भवतु मे देवी त्वत्प्रसादान्मयि स्थिता। इति श्री अथर्वणरहस्ये श्री लक्ष्मीहृदयस्तोत्रं सम्पूर्णम्। ಲಕ್ಷ್ಮೀ ಹೃದಯ ಸ್ತೋತ್ರ ಜೊತೆ ಶ್ರೀ ನಾರಾಯಣ ಹೃದಯ ಸ್ತೋತ್ರನೂ ಜಪ ಮಾಡಬೇಕು. ನಾಳೆಯ ಸಂಚಿಕೆಯಲ್ಲಿ ಶ್ರೀ ನಾರಾಯಣ ಹೃದಯ ಸ್ತೋತ್ರ.